నరేంద్ర బాబు గారి సారథ్యంలో ఒకే బ్రాంచ్ తో 4 ఏళ్లలో 4366 ఫ్రీ మెడికల్ సీట్లు. నీట్ 2025 షార్ట్ టర్మ్ కోర్స్ లో చేరండి. మార్చి 15 నుండి క్లాసులు. శ్రీ కోర్స్ రేట్స్ విజయవాడ. ఫోన్ 9858218888. రావంతో మరుతో విష్ణురగ్నిః మమాంతరిక్షమృగోపమస్తు మహ్యం వారః పవతాంకామే అస్మిన్ మయి దేవా ద్రవిణమాయజంతాం మయ్యాశీరస్తు మయి దేవహూతిః యాహోతారావనిషంత పూర్వేరిష్టా తనువాసు వీరాః మహ్యం యజంతు మమ యాని హవ్యాకూతిః సత్యామనసో మే అస్తు येनो मानिगाङ्गतमच्चनाहं विश्वे देवासो अधिवोचतमे देवी षडुर्वीरुरुणः कृणोत विश्वे देवास इह वीरयध्वम् स्महि प्रजया मातनोभिर्मारथामद्विषते सोमराजन् मन्युं प्रतिनुदन् पुरस्ताददब्धो गोपाः परिपाहि नस्त्वं यन्तु निगुतः पुनस्ते महिषान् चित्तं प्रबुधा विनेशतु धाता धातॄणां भुवनस्य यस्पतिर्देवगुं सवितारमभिमातिशाहम् इमं यज्ञमश्विनो बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् नो महिषः शर्म यगुंसदस्मिन् हवे पुरुहूतः पुरुक्षु प्रजायै हर्यश्वमृडयेन्द्रमानो रीरिषो मापरादा येन सपत्ना अपते भवन्त्विन्द्राग्निभ्यामवबाधामहे तावो रुद्रादित्या उपरिस्पृशं मोग्रन्येत्तारमधिराजमकृरन् सर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धनजित् अश्वजिद्यः नो यज्ञं विहवे जुषस्वास्य कुर्मो हरिवो मेदि नन्द्वा आत्मन्वद सृजता कामयता समात्मना पद्येयेति आत्मन्नात्मन्नित्यामन्त्र तस्मै दशमगोहूतः प्रत्यशृणोत् दशहूतो हवैनामैषः एतन्दशहोतगोसन्तम् दशहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता सप्तमगोहूतः प्रत्यशृणोत् सप्तहूतो भवत् सप्तहूतो हवैनामैषः वा एतगुं सप्तहूतगुं सन्तम् सप्तहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै षष्ठगुंहूतः प्रत्यशृणोत् षड्भूतो भवत् षड्भूतो हवैनामैषः एतगुं षड्भूतगुं सन्तम् षड्भूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै पञ्चमगुंहूतः प्रत्यशृणोत् पञ्चहूतो भवत् पञ्चहूतो हवैनामैषः वा एतं पञ्चहूतगुं सन्तम् पञ्चहूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै चतुर्थगुंहूतः प्रत्यशृणोत् चतुर्हूतो भवत् चतुर्हूतो हवैनामैषः वा एतगुं चतुर्हूतगुं सन्तम् चतुर्हूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः समब्रवीत् तम्मै मेनेदिष्टगुंहूतः प्रत्यश्रौषे वयैनानाख्यातार इति स्वान्नुहैनागुश्चतुर्होतार इत्याचक्षते तस्माच्छुश्रूषुः पुत्राणागुं हृद्यतमः निर्दिष्टो हृद्यतमः निर्दिष्टो ब्रह्मणो भवति एवं वेद ॐ सत्यज्ञानसुखस्वरूपममलं क्षेराद्रिमध्यस्थितं योगारूढमति प्रसन्नवदनं भूषा सहस्रोज्ज्वलं त्र्यक्षं चक्रपिनाकसाभजगरान् बिभ्राणवर्कच्छविं छत्रीभूतफणीन्द्रमिन्दुधवलं लक्ष्मीनृसिंहं भजे
జై నరసింహ జై నరసింహ జై నరసింహ జై నరసింహ జై నరసింహ జై నరసింహ దేవీం వాచమజనయంత దేవాస్తాం విశ్వరూపాః పశవో వదంతి సానో మంద్రేశమూర్జందుహానా ధేనుర్వాగస్మానుపసుష్టుతైతు అయం ముహూర్త సుముహూర్తోస్తు. హలో హలో